नमः हरिः ॐ गणानाम् त्वा गणपतिगुम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पतः नः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः अस्य श्रीरुद्रस्य प्रश्नस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः मयो भवेद दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः शिवकराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः मयो भवे च